अथ श्रीवाराही कवचम् व्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादि मातृभैरवसेविताम् ज्वलन्मणिगणप्रोक्त मकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधम् बिभ्रति मुसलम् हलम् पात्वा हिंस्रान् हि कवचम् भुक्तिमुक्तिफलप्रदम् पटे त्रिसन्ध्यम् रक्षार्थम् घोरशत्रुनिवृत्तिदम् वार्तालिमे शिरः पातु घोराहीपालमुत्तमम् नेत्रे वराहवदना पातु कर्णौ तदाञ्जनी ग्रानम् मेरुन्दिनी पातु मुखम् मे पातु जन्दिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कण्ठमादरात् स्कन्दौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढाकरौ पातु कुचौ कृष्णमृगाञ्जिताम् नाभिं च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गम् पातु च कट्यां मे मेढ्रम् पातु च केदिनी गुदम् मे क्रोधिनी पातु जगनं स्तम्भिनी तथा चण्डोच्चण्डश्चोरुयुगम् जानुनी शत्रुमर्दिनी जङ्गाद्वयम् भद्रकाली महाकाली च गुल्पयो पादात्यङ्गुलिपर्यन्तम् पातु चोन्मत्तभैरवी सर्वाङ्गम् मे सदा पातु कालसङ्कर्षिणी तथा युक्ता युक्ता स्थितम् नित्यम् सर्वपापात् प्रमुच्यते सर्वे समर्थ्य संयुक्तम् भक्तरक्षण तत्परम् समस्तदेवता सर्वम् सव्यम् विष्णोः पुरार्दने सर्वशत्रुविनाशाय शूलिना निर्मितम् पुराम् सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचम् नित्यम् त्रिसन्ध्यम् यः पठेन्नरः तथाविधम् भूतगणा न स्पृशन्ति कदाचन आपदश्चत्रुचोरादिग्रहदोषाश्च सम्भवाः मातापत्रम् यथा वत्सम् धेनुः पक्ष्मेव लोचनम् तथाङ्गमेव वाराही रक्षा रक्षाति सर्वदा इति श्रीवाराही कवचम् सम्पूर्णम्।